जय श्री राम, जय हनुमान, जय बालाजी महाराज की जय। बंधुगण, आज नूतन वर्षर नूतन लक्ष्य नहीं लक्ष्य पूरणार्थी महाबलशाली सर्वसंकटहारी मनस्कामना पूरणार्थी महाबली हनुमान जी महाराज को यही दिव्य मंत्र द्वारा स्मरण कले सर्वसिद्धि प्राप्त होता है। तेणु बंधुगण, यही मंत्र को 108 थर जप किंबा श्रवण कले आपण मानकर समस्त मनस्कामना मनोवांछा पूर्ण हेबो, समस्त विपद संकटरू हनुमान जी उद्धार करिवे। आसंतु एही मंत्र को 108 थर श्रवण करिबो। ताहा पूर्वरु सनातन धर्म सहित जोड़ी होई रहिबा पई लिसा मोहंती मोटिवेशनल लाइफ चैनल को सब्सक्राइब करी वीडियो को गोटे लाइक निश्चय कर दियंतु एवं कमेंट रे जय श्री राम, जय हनुमान निश्चय लिखंतु। ओम श्री पवन पुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय पंचमुखाय हनुमते रामदूताय त्रयंबकाय मारुतिनंदनाय च नमस्तुते। ओम श्री पवनपुत्राय सूर्यकोटि समप्रभाय
પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય મારુતિનંદનાય ચ નમસ્તુતે. ઓમ શ્રી પવનપુત્રાય સૂર્યકોટિ સમપ્રભાય પંચમુખાય હનુમતે રામદૂતાય ત્રયંબકાય
मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ
श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते
रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय
मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोऽस्तुते। ॐ श्री
पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय पंचमुखाय हनुमते रामदूताय त्र्यंबकाय मारुतिनंदनाय च नमोस्तुते। ॐ श्री पवनपुत्राय सूर्यकोटिसमप्रभाय
पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोस्तुते। ॐ श्रीपवनपुत्राय सूर्यकोटिसमप्रभाय पञ्चमुखाय हनुमते रामदूताय त्र्यम्बकाय मारुतिनन्दनाय च नमोस्तुते।